कार्यं कुर्वन्तः स्मः वा अनुचितं कार्यं कुर्वन्तः स्मः वा इति प्रमाणं तत्र कः अस्ति? वयमेव, अस्माकं मनः एव इति ज्ञातवन्तः भवतु। तदनन्तरं परिचयपुस्तकस्य पुनस्मारणमपि कृतवन्तः। परिचयपुस्तके किम् आसीत् इति ज्ञातवन्तः आस्म। परिचयस्तरे द्वितीयस्तरे विशेषणविशेष्यभावः तथैव कर्तरिप्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति प्रयोगत्रयमासीत्। तथैव चित्तजनप्रयोगः, तत्र विशेषणविशेष्यं संख्याविशेषणमपि आसीत् द्विविधं, तेषां पुनस्मारणमपि। तथैव विधिलिङ्लकारः, लिङ्लकारे अर्थत्रये भवति इति वयं पठितवन्तः आस्म। संभावना तथैव विधिः द्विविधं भवति। लोट् लकारार्थे अपि भवति। अत्र कर्तरि कर्मणि प्रयोगानां किञ्चित् यावत् पठनमपि कृतवन्तः वर्तमानकाले, भूतकाले, भविष्यत्काले, तव्यत् अन्यर् एवं भिन्न प्रत्ययानां लकाराणां च कर्तरि कर्मणि रूपाणां किञ्चित् यावत् पुनस्मारणं कृतवन्तः, स्पष्टतया ज्ञातवन्तः आस्म भवतु। अद्यतनकक्षायां शिक्षापुस्तकस्य प्रथमे पाठे कृत् अन्ताः कृदन्ताः पूर्वमेव पठितवन्तः। क्रियापदं द्विविधं भवति, एकं तिङ् अन्ताः तिङन्ताः, तथैव कृत् अन्ताः कृदन्ताः इति। तिङ् अन्ताः तिङन्ताः इति कः अर्थः? तत्र 18 प्रत्ययाः भवन्ति। 18 प्रत्ययाः परस्मैपदी तथैव आत्मनेपदी धातूनां प्रत्ययाः भवन्ति। तिप् धस् झि मिप् वस् मस् इति सर्वं प्रवेशस्तरेव अन्तिमे पाठे पठितवन्तः प्रत्ययाः के इति। तदेव तिङ् प्रत्ययाः इति वदामः। 18 परस्मैपदी दशलकाराणां नवरूपाणां नव प्रत्ययाः, तथैव आत्मनेपदी क्रियापदानां नवरूपाणि भवन्ति किल। वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहेति। अहं लट्लकारे एव वदन् अस्मि। तेषां प्रत्ययानां प्रत्याहार नाम किमस्ति? संस्कृते तिङ् प्रत्ययः इति वदामः। तत्र तिङ् प्रत्ययः अथवा तिङ् प्रत्याहारः, तिङन्तक्रियापदानि अपि बहूनि लैक् तिङ् इति उक्त्वा नामानि वदामः। एवं तिङ् प्रत्ययः, तिङ् क्रियापदानि, तिङन्त प्रत्याहारः इत्यपि भवतु। तथैव कृदन्तप्रत्ययाः, तिङन्तप्रत्ययाः दशलकाराः एव भवन्ति। लेट् लकारं तदपि योजयित्वा 11 इति भवति। तद् वेदेषु एव भवति, परन्तु तिङ् प्रत्ययाः दशलकारेषु परस्मैपदी तथैव आत्मनेपदी धातूनां प्रत्ययाः भवन्ति। पिन्नोट्टुकला इरुक्कुम्। कृत् प्रत्ययाः के इति चेत्, कृत् प्रत्ययाः बहवः प्रत्ययाः सन्ति। प्रायः 50 प्रत्ययाः सन्ति इति पुस्तके अस्माकं गुरवः वदन्ति। इतोपि अधिकाः अपि सन्ति, तथापि 50 सन्ति इति, 150। तत्र वयं प्रायः तव्यत् अनियर्, इक्त प्रत्ययः, तुमुन् प्रत्ययः, इक्त्वा प्रत्ययः, लिप् प्रत्ययः, अन्यत् किम् अस्ति? लिप्, इक्त्वा, तुमुन्, इक्तवतु पठितवान् पठितवती इति क्रियारूपं पठितवन्तः। तत्र इक्तवतु प्रत्ययः। एवं केचन प्रत्ययानां पठनम् अस्माभिः कृतमस्ति। तेषु प्रत्ययेषु एकः प्रत्ययः भवति शत्रु प्रत्ययः।
शत्रुप्रत्ययः अपि पठितवन्तः परिचयपुस्तके एव किं क्रियापदानां सङ्ग्रहः इति पठितवन्तः किल तत्रैव आसीत् शत्रुप्रत्ययः अपि तस्य पठनमपि कृतवन्तः तथापि अस्मिन् कक्षायाम् अत्र किं शिक्षापुस्तके पूर्णतया कृदन्तप्रत्ययेषु शत्रुप्रत्ययानां पठनम् अस्माभिः क्रियते एव शत्रुप्रत्ययः कुत्र भवति कथं प्रयोगः करणीयः इति चेत् परस्मैपदी धातूनां प्रत्ययः भवति एषः परस्मैपदी धातवः सन्ति तत्र शत्रु इति प्रत्ययं योजयामः तदा क्रियापदस्य रूपं सिद्ध्यति क्रियापदं कथं भवति इति चेत् तत्र पुल्लिङ्गे अत्र पठन्तः स्मः गच्छति क्रियापदं स्वीकुर्मः गम् धातुः शत्रुप्रत्ययः तदा गच्छन् इति पुल्लिङ्गे स्त्रीलिङ्गे गच्छन्ति इति नपुंसकलिङ्गे गच्छत् इति क्रियारूपं सिद्ध्यति मित्राणि कथं भवति कः अर्थः इति चेत् एकं कार्यं समानसमये क्रियते अन्यत् कार्यमपि क्रियते तदा शत्रुप्रत्ययं योजयित्वा पठामः समानसमये एकं कार्यं न नानाविधकार्याणि कर्तुं शक्नुमः बहवः कार्याणि बहूनि कार्याणि तत्र प्रायः एकं कार्यं करोति तस्मिन् समये एव अन्यत् अपि कार्यं करोति तदा पूर्वं यत् कार्यं क्रियते या क्रिया क्रियते तत्र एव शत्रुप्रत्ययः भवति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे तर्हि उदाहरणार्थं कथं भवति बालकः गच्छति गीतं गायति तर्हि गमनकार्यमपि नमस्कारः कण्ण तर्हि तत्र गमनकार्यमपि क्रियते तेन तथैव गीतगानमपि क्रियते कथं वदामः वाक्यं बालकः गच्छन् गीतं गायति तर्हि पूर्वं यत् कार्यं क्रियते इत्युक्ते या क्रिया क्रियते तत्र बालकेन तत्र एव शत्रुप्रत्ययः भवति तर्हि बालकः गच्छन् गीतं गायति तर्हि बालिका इति चेत् बालिका गच्छन्ती गीतं गायति यानमस्ति शब्दं करोति यानं गच्छति शब्दं करोति तर्हि यानं गच्छत् शब्दं करोति यानं नपुंसकलिङ्गः अतः गच्छत् इति नपुंसकलिङ्गक्रियापदम् इत्युक्ते शत्रु क्रियारूपं भवति तर्हि आङ्ग्लभाषायां किं वदामः प्रेसेंट कंटिन्यूअस टेन्स इति वक्तुं शक्यते सामान्यतया वर्तमानकालार्थे एव भवति अत्रापि एतद् कालं न सूचयति तथापि वर्तमानकालार्थे इत्युक्ते श्वः गच्छन् अद्य गच्छन् यः गच्छन् कदा भवन्तः कदाचित् प्रयोगं कुर्वन्तु परन्तु क्रियापदस्य रूपं समानं भवति अत्र एतद् शत्रु इति एकः प्रत्ययः कृदन्तक्रियापदं स्मरामः एतदस्ति पुल्लिङ्गे भवान् शब्दवत् स्त्रीलिङ्गे भवती शब्दवत् नपुंसकलिङ्गे जगत् शब्दवत् भवति कः अर्थः विभक्तिरूपाणि अपि भवन्ति तस्य पठनमपि अग्रे करिष्यामः किञ्चित् यावत् विवरणम् उक्तवान् अस्मि पश्यन्तु प्रायः एतद् क्रियापदं बहु सरलमेव क्रियापदस्य अन्ते तिकारः भवति ति इति तद् निष्कासयामः शत्रुप्रत्ययं योजयामः तदा क्रियारूपं सिद्ध्यति गच्छ इन् गच्छन् पठ इन् पठन् लिख इन् लिखन् तर्हि किं कुर्मः अत्र प्रायः बहुवचनान्तक्रियापदे गच्छन्ति पठन्ति लिखन्ति इति भवति तत्र तिकारं निष्कासयन्तु तदा शत्रुरूपं पुल्लिङ्गे सिद्ध्यति स्त्रीलिङ्गे इन्ति इति भवितव्यं नपुंसकलिङ्गे इत् भवति இந்த திங்கந்த பிரத்யயத்துக்கு இன்னொரு பேர் என்ன அப்புறம் நாம கிம்
आख्यातप्रत्ययः स्मरामः तिङन्तप्रत्ययः अथवा आख्यातप्रत्ययः நடுவுல சேர்த்தி போலயே 10 கணங்களை பிரிச்சுட்டோம் அந்த கிரியாபதங்களை இந்த நடுவுல சேர்த்திக்கிறதுனால அந்த இந்த கணத்துல வரக்கூடிய கிரியாபதத்துக்கு நடுவுல இருக்கக்கூடிய எழுத்து இதுதான் இருக்கணும் அப்படின்ட்டு பேரெல்லாம் வச்சிருக்கோம் அந்த நடுவுல வரக்கூடிய எழுத்துக்கு பேர் என்ன அதனால 10 குரூப்பாவே பிரிச்சுட்டோம் அந்த கிரியாபதங்களை ஞாபகம் இல்லையா நடுவுல வரக்கூடிய எழுத்துக்கு பேர் என்னன்ட்டு विकरण प्रत्ययः विकरण प्रत्ययः सम्यक् धातुः विकरण प्रत्ययः तथैव आख्यात प्रत्ययः இந்த மூன்று விஷயங்கள் சேர்ந்ததான் ஒரு கிரியாபதம் சித்தியதி धातुः நடுவுல வரக்கூடிய அந்த விகரண प्रत्ययः கடைசில आख्यात प्रत्ययः तिङन्त प्रत्ययः इत्येव अर्थः एतत् त्रयमपि मिलित्वा एव एकं क्रियापदं सिद्ध्यति इति प्रवेशस्तरे एव ज्ञातवन्तः आस्म भवतु स्मारितवान् अत्रापि किं दत्तम् अस्ति तावदेव अत्र कानिचन उदाहरणानि अपि सन्ति अस्मासु एकः क्रमेण आगत्य पठामः पठन्तु छात्रः पठन् निद्रां कृतवान् सम्यक् उत्तमम् मानवन् पठितुक्कोण्डे उरङ्गिविट्टान् सम्यक् माता अनुवादः कर्तव्यः इति नास्ति पठनसमये एव ज्ञायते वाक्यं तु सरलमेव साक्षात् संस्कृते यदस्ति तद् पठामः सम्यक् माता उत्तमम् बालः क्रीडन् मुदितवान् सम्यक् सः नमन् प्रार्थयति समीचीनं माता उत्तमम् अशोकः गच्छन् धेनुं दृष्टवान् सम्यक् माता भक्तः देवं पश्यन् प्रदक्षिणं कृतवान् समीचीनम् एषः सुरां पिबन् लोकमेव विस्मृतवान् उत्तमम् यः धावन् आगतवान् सः गोपालः सम्यक् वटुः श्लोकं स्मरन् उच्चारितवान् उत्तमं मातः रजकः वस्त्रं क्षालयन् तिष्ठति सम्यक् मातः लेखः लिखन् एव गानं शृणोति लेखः वा लेखकः वा क्षम्यतां गुरुजी लेखकः लिखन् एव गानं शृणोति क्षम्यतां गुरुजी सम्यक् माता उत्तमम् शिशुः स्खलन् पतितवान् सत्यम् उत्तमम् गायकौ गायन्तौ नेत्रे निमीलितवन्तौ उत्तमम् यात्रिकौ मार्गं पृच्छन्तौ तीर्थयात्रां कृतवन्तौ तीर्थयात्रां वा तीर्थयात्रां वा तीर्थयात्रां कृतवन्तौ यात्रा इति स्त्रीलिङ्गपदम् उत्तमम् कपयः खादन्तः एव उत्पतितवन्तः उत्तमम् दुर्जनाः निन्दन्तः कलहं कृतवन्तः उत्तमम् सर्वे चलन्तः सम्भाषणम् आरब्धवन्तः उत्तमम् नृपाः न्यायम् अनुसरन्तः प्रज्ञाः रक्षितवन्तः प्रज्ञाः वा प्रजाः वा प्रजाः रक्षितवन्तः प्रजाः रक्षितवन्तः उत्तमं माता स्वागतम् भारवाहः पेटिकां वहन्तः एव पानीयं पीतवन्तः उत्तमम् आरक्षकाः सर्वान् परिशीलयन्तः अग्रे गतवन्तः उत्तमम्
कलाविद कलाविदः சொல்லுங்க சொல்லுங்க वदतु माता वदतु शुगन्ति माता ओके कलाविदः इतिहासं वर्णयन्तः देवालयं दर्शयन्ति अत्र पश्यतु कलाविद् कलाविदौ कलाविदः विद्विदौ विदः इति पदं बहुवचनम् एकवचनं नास्ति दकारान्तः पुल्लिङ्गः ओके गुरुजी किञ्चित् लिखामः एतादृशे विशेषपदानि पश्यामः चेत् रामः एव अस्ति किल एकवचने तर्हि वर्णयन्तः इति क्रियापदं बहुवचने किमर्थम् इति प्रश्नः भवतु तर्हि पश्यन्तु मित्राणि अत्र बहूनि वाक्यानि पुल्लिङ्गे एव सन्ति तर्हि एषः अत्र एषा या क्रिया अस्ति गच्छन् पठन् लिखन् इति पुल्लिङ्गे भवति तदपि एकवचनं द्विवचनं बहुवचनमपि अस्ति एकवारं स्वयमेव उदाहरणानि वदामः पुल्लिङ्गे एव भवन्तः यां क्रियाम् इच्छति तां क्रियां प्रयोगं कृत्वा वाक्यानि वदन्तु पुल्लिङ्गे एव पुनः स्मारयामि पतिः सहोदरः अथवा पुत्रः छात्रः अध्यापकः राजा वदन्तु एषः सः रामः कृष्णः बालकः पठन् दूरदर्शनं पश्यति सत्यम् उत्तमम् अध्यापकः पाठयन् कृष्णफलके लिखति सम्यक् मातः उत्तमम् शिशुः पतन् रोदिति शिशुः पतन् रोदिति उत्तमम् रामः खादन् निद्रां करोति खादन् निद्रां करोति उत्तमम् माता पचन्ती श्लोकं वदति स्त्रीलिङ्गे भवतु उत्तमम् गायकः गायन् गच्छति उत्तमम् व्याघ्रः धावन् गर्जनं करोति व्याघ्रः धावन् गर्जनं करोति उत्तमम् पाचकः पचन् वदति उत्तमम् ஆஞ்சநேயர் ராமரை நினைத்தவாறே இருக்கிறார் वदन्तु आञ्जनेयः रामं स्मरन् अस्ति अस्ति अथवा भवति क्रियापदं योजयामः उत्तमम् अत्रापि पश्यन्तु अर्थत्रयं भवति तमिळ् भाषायां पठन् न படித்தவாறே அல்லது பठन् न படித்துக் கொண்டிருக்கக்கூடிய எவனோ அவன் அப்படின அர்த்தத்துல भवति अर्थे अपि भवति अथवा पठन् न படித்துக்கொண்டே படித்தவாறே படித்துக் கொண்டிருக்கக்கூடியவன் எவனோ அவன் அல்லது படித்துக்கொண்டே एवं त्रिषु अर्थेषु भवति मित्राणि नामपदरूपेण भवति स्मरामः एतद् शत्रुप्रत्ययः पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे नामशब्दः भवति कथं भवति पुल्लिङ्गे भवत् शब्दवत् भवान् भवन्तौ भवन्तः इति अस्ति तथैव भवति पठन् पठन्तौ पठन्तः पठन्तं पठन्तौ पठतः विभक्तिरूपाणि अपि अग्रे सन्ति पठामः किञ्चित् अतः स्मर्यतां पुल्लिङ्गे भवत् शब्दवत् स्त्रीलिङ्गे नदी अथवा गौरी अथवा प्रायः प्रवेशपुस्तके गौरी इति शब्दः आसीत् नदी शब्दवत् भवति स्त्री नपुंसकलिङ्गे जगत् शब्दवत् तर्हि गच्छत् गच्छति गच्छन्ति जगत् जगति जगन्ति इति पठितवन्तः तथा भवति अन्य उदाहरणानि वक्तुम् इच्छन्ति चेत् वदन्तु नो चेत् अग्रे गच्छामः मातामहः देवं नमन् मालां रचयति सम्यक् माता उत्तमम् तन्दै स्नानं செய்தவாறே श्लोकं சொல்கிறார் पिता स्नानं कुर्वन् देवं श्लोकं वदति सम्यक् कुर्वन् इति भवति करोति क्रियापदं विशेषक्रियापदानां शत्रुप्रत्ययरूपाणां पठनमपि अग्रे अस्माभिः क्रियते एव तदपि अस्ति अत्र सामान्यक्रियापदं विशेषक्रियापदानि कानि
शृणोति करोति तत्र विकरणप्रत्यय मध्ये यदस्ति नडुलु इरुक्कुडिय एळुत्तु तत्र अकारं विना अन्यानि अक्षराणि भवन्ति चेत् तानि क्रियापदानि विशेषक्रियापदानि माता उक्तवती सत्यं शृणोति ददाति करोति रोदिति चिनोति बहूनि स्नाति बहूनि क्रियापदानि विशेषक्रियापदानि भवन्ति तत्र तेषां रूपं किञ्चित् यावत् परिवर्तितं भवति बहु परिवर्तनं न भवति किञ्चित् यावत् तत्र क्रियापदस्य रूपं वडिवं मारि इरुक्कुम अदु अवश्यं पठनीयमेव भवतु करोति कि कर्वन् इत्येव भवति किल इति प्रश्नः भवति तद् विशेषक्रियापदम् अतः कुर्वन् एव भवति कर्वन् इति न भवति न गच्छति गच्छन् लिखति लिखन् सामान्यतया उडने सोल्लिडलाम विशेषक्रियापदं कोंजं योसने पण्णि सोल्लணும் अस्तु भवतु स्खलति इति क्रियापदं स्खलन् वळुकुदल् गायति पृच्छति खादति निन्दति सामान्यक्रियापदानि एव अस्तु वाक्येषु किमपि अस्पष्टता अस्ति वा परिशीलयति इति परिशीलयति कः अर्थः செக் பண்றது டெஸ்ட் பண்றது சத்தியம் செக் பண்றது அப்படின்னு அர்த்தம் போலீஸ் காவல் वदतु मतः करेक्शन्स् ಅದಕ್ಕೆ என்ன महोदय करेक्शन् इति प्रायः परिशीलयति इति क्रियापदम् अन्यत् परिष्करोति इति वक्तुं शक्नुमः वा इति न ज्ञायते एकक्षणम् अहं दृष्ट्वा एव वदामि अहमपि न स्मरामि क्षम्यताम् किम् अस्ति पदम् आङ्ग्लपदं करेक्शन्स् अस्तु मतः संशोधनं करोति इति संशोधयति इति क्रियापदमस्ति मतः अस्तु महोदय आमां शोधनं करोति किल करेक्शन् तत्र किम् अस्ति वा सम्यक् वा संशोधनम् इति पदमस्ति संशोधयति अथवा संशोधनं करोति इति क्रियापदस्य विभज्य प्रयोगं कर्तुं शक्नुमः अस्तु वर्णयति परिशीलयति वहति अनुसरति सर्वं सामान्यक्रियापदानि एव अत्र एकं पदं विशेषपदम् आसीत् कलाविदः कलाविदौ कलाविदः इति दकारान्तः पुल्लिङ्गः शब्दः एतस्य रूपं बहुवचनमस्ति स्मर्यताम् अस्तु पदानि अपि स्पष्टानि अत्र क्रियापदं कथं सिद्ध्यति इत्यपि किञ्चित् यावत् विवरणमस्ति शत्रुप्रत्ययः तत्र धातुः प्लस् शत्रु इति प्रत्यये अत् इति रूपम् एव तिष्ठति अवशिष्टं यत् शकारः ऋकारः गच्छति तद्द्वयमपि निष्कास्य इष् तथैव ऋ अक्षरं न भवति अत् इति रूपम् अस्ति तर्हि लिख् अत् लिखत् इति प्रातिपदिकमेव सिद्ध्यति मूलरूपं प्रातिपदिकं भवति ततः एव क्रियारूपं किं विभक्तिरूपेषु योजयामः विभक्तिरूपाणां पदानां
प्रत्ययाः के क्रियारूपाणां प्रत्ययाः लकाररूपक्रियापदानां प्रत्ययाः के धातु இல்ல லகார ரூபங்கள் வரக்கூடிய பின்னொட்டுக்கள் எவைகள் அது திங்க் திங்க் பிரத்யயः इति वदामः அதே மாதிரி நாமபதங்களுக்கு என்ன பிரத்யயः நவுன் ப்ரனவுனுக்கு நாமபதம் சர்வநாமபதத்துக்கு सुप् प्रत्यय वेरी गुड सुप् सु औजस् अम् औक्षस् इति प्रत्ययाः भवन्ति स्मरामः कुत्र कुत्रापि न दर्शितवान् अहं भवतु चिन्ता नास्ति अग्रे कदाचित् पठिष्यामः यथा सर्वनामपद क्रियापदानां तिङ् प्रत्ययाः इति योजयामः तथैव नामपदानामपि प्रत्ययाः भवन्ति सुप् इति सून् मोदल्ल प्रथमाविभक्ति एकवचनतोडिय प्रत्ययः इप्पन्றது सप्तमी विभक्तेः बहुवचनस्य प्रत्ययः அது இப்புல முடியும் அதனால சுப் इति प्रत्याहार zip file மேக் பண்ணி सुप् प्रत्ययाः इति वदामः तेषां रूपं किं भवति सु औजस् अम् औक्षस् इति प्रत्ययाः भवन्ति तेषां वदनम् अग्रे पश्यामः अदु सेतिपो नामपदानां नामपदेषु सर्वनामपदेषु प्रातिपदिकतोड अदु सेतिन्नोना अदु क्रिया विभक्ति रूपं सिद्ध्यति तर्हि लिखत् प्लस् सु लिखन् इति पुल्लिङ्गे भवति लिखत् प्लस् सु लिखन्ति इति स्त्रीलिङ्गे लिखत् प्लस् सु नपुंसकलिङ्गे लिखत् इति एव तिष्ठति अवशिष्ठति शत्रुप्रत्यये किमस्ति शकारः ऋकारः गच्छति अत् इति एकः प्रत्ययः अवशिष्ठति तदा लिख् प्लस् अत् लिखत् इति प्रातिपदिकं प्रातिपदिकात् विभक्तिरूपं विभक्तिप्रत्ययान् योजयामः तदा पुल्लिङ्गे लिखन् इत्येव क्रियारूपं सिद्ध्यति मित्राणि तदेव अत्र दत्तमस्ति क्रीड् प्लस् शत्रु मध्ये अत् इति क्रीडत् इति प्रातिपदिकं दा मूलशब्दं दा उपविश्य प्लस् शत्रु अत् इति उपविश्यत् इति प्रातिपदिकं ततः एव उपविशन् इति क्रियारूपं सिद्ध्यति परस्मैपदी धातूनां एव शत्रुप्रत्ययं योजयामः आत्मनेपदी धातुभ्यः शानज् इति प्रत्ययः भवति प्रायः शानज् प्रत्ययः बहु सरलमेव वन्दमानः वन्दमाना वन्दमानं कम्पमानः कम्पमाना कम्पमानम् इति पुल्लिङ्गे रामशब्दवत् स्त्रीलिङ्गे आकारान्तः नदी शब्द क्षम्यताम् आकारान्तः सीता अथवा रमा शब्दवत् नपुंसकलिङ्गे वनशब्दवत् भवति अथवा ज्ञानशब्दवत् भवति शानज् प्रत्ययः बहु सरलं शत्रुप्रत्ययः एव किञ्चित् यावत् अध्ययनं करणीयमेव भवतु शानज् प्रत्ययः अग्रे भवति कुत्र योजयामः शानज् प्रत्ययः आत्मनेपदी धातुभिः योजयित्वा पठामः परस्मैपदी धातुभ्यः शत्रुप्रत्ययः भवति इति अत्र किञ्चित् विवरणं दत्तमस्ति क्रियारूपमपि अत्र पुल्लिङ्गे प्रातिपदिकं पतत् इत्येव प्रातिपदिकं पत् प्लस् शत्रु अत् इति प्रत्ययः भवति तदा पतत् इति प्रातिपदिकं ततः विभक्तिरूपेषु विभक्तिप्रत्ययान् योजयामः पठन् इति पुल्लिङ्गे पतन् इति पुल्लिङ्गे स्त्रीलिङ्गे पतन्ति इति भवति नपुंसकलिङ्गे पतत् इति भवति प्रातिपदिकं यथा भवति तथैव जगत् शब्दवत् क्रियारूपम् एकः सरल उपायः दत्तः अस्ति अत्र किमस्ति क्रियापदस्य वर्तमानकालः लट्लकारः बहुवचनरूपं प्रथमपुरुषः बहुवचनरूपं तत्र पठन्ति लिखन्ति गच्छन्ति कुर्वन्ति शृण्वन्ति एवं इन्ति इन्ति भवति तेषां क्रियापदानाम् अन्ते तिकारः भवति அந்த தி எடுத்துட்டோம்னா शत्रु प्रत्ययः साक्षात् शत्रु प्रत्ययः प्रथमपुरुषः एकवचनं प्रथमा विभक्तिः एकवचनं पुरुषः अल्ल अत्रापि एकविषयं वक्तुं विस्मृतवान् अत्रापि पुरुषभेदः नास्ति पुरुषभेदः नास्ति इत्युक्ते कः अर्थः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति भिन्न भिन्नं नास्ति बालकः गच्छन्
त्वं मध्यमपुरुष पुल्लिङ्गे अस्ति चेत् आरच्చి நம்ம பார்த்து எப்படி சொல்லுவோம் त्वं गच्छन् इति अस्ति त्वं गच्छन् अस्ति अहं पुरुषः अस्मि इति चेत् अहं गच्छन् अस्मि गच्छन् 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 एव भवति पुरुषभेदः नास्ति परन्तु लिङ्गभेदः अस्ति लिङ्गभेदः अस्ति उत्तमं तद् स्मारितवान् स्मर्यतां पुरुषभेदः नास्ति लिङ्गभेदः अस्ति उत्तमं तथैव विभक्तिरूपाणि भवन्ति इति ज्ञातवन्तः क्रियारूपं साक्षात् न ज्ञानीमः क्रियारूपं தெரியல அப்படினா வர்த்தமான காலस्य பிரதம புருஷस्य பகுவச்சன ரூபம் தீ எடுத்துட்டா போறோம் நேரடியா புல்லிங்கத்துல கிடைக்கும் ஸ்திரீலிங்கத்துல இல்லை புல்லிங்கே பிராப்தமः गच्छन् लिखन् पठन् इति एक सरल उपायार्थं दत्तमस्ति अन्यत् किं तावदेव शत्रुप्रत्ययः विभक्तिरूपाणि भवन्ति पुल्लिङ्गे पठन् पठन्तौ पठन्तः लिखन् लिखन्तौ लिखन्तः इति दत्तः अस्ति वयं पूर्ण भवान् शब्दं जानीमः अवश्यम् एतदपि जानीमः एव अभ्यासः दत्तः अस्ति अभ्यासम् अत्रैव समापयामः अधो निर्दिष्टानां लट्लकार बहुवचनान्तं रूपं शत्रन्तं पुल्लिङ्ग प्रथमैकवचनान्तं रूपं च उदाहरणानुसारं लिखत अत्र लिखत इति क्रियापदं कः लकारः लोट् लकारः बहुवचनं मध्यमपुरुषः उत्तमं लिखन्तु इति अर्थः एळुदुङ्गल् उत्तमम् उदाहरणार्थम् अत्र पतति पतन्ति पतन् इति भवति तर्हि अत्र अहं लिखितवान् अस्मि मम पुस्तके वदन्तु सम्यक् सर्वेभ्यः क्रीडन्ति क्रीडन् क्रियापदं पठतु प्रश्नः अपि क्रीडति क्रीडति क्रीडन्ति क्रीडन् उत्तमं अतः नमति नमन्ति नमन् गच्छति गच्छन्ति गच्छन् पश्यति पश्यन्ति पश्यन् उत्तमं धावति धावन्ति धावन् उत्तमं मिलति मिलन्ति मिलन् सम्यक् यच्छति यच्छन्ति यच्छन् यच्छन् उत्तमं स्मरति स्मरन्ति स्मरन् सम्यक् मातः वहति वहन्ति वहन् ताडयति ताडयन्ति ताडयन् सम्यक् नृत्यति नृत्यति नृत्यन्ति नृत्यन् शोभनं भजति भजन्ति भजन् उत्तमं मतः दण्डयति दण्डयन्ति दण्डयन् दण्डयन् उत्तमं कुप्यति कुप्यन्ति कुप्यन् उत्तमं प्रविशति प्रविशन्ति प्रविशन् प्रविशन् इति सरलानि क्रियापदानि एव क्रियापदेषु संशयः अस्ति वा மகாதேவ அந்த பஷ்யந்தி மாத்திரம் சில சமயம் திருஷ்ய யூஸ் பண்ணி சொல்றோம் சில இல்ல சமயம் திருஷ்யல்ல இல்ல மத்தः திருஷ்யல்ல எங்க வரும்னா அது மூல சப்தத்தோட வரும் சத்தியமேவ परन्तु पश्यति क्रियापदस्य धातुः दृश्य धातुः एव इक्त्वालला दृष्ट्वा தான் வரும் மத்தः ஆனா இந்த சத்ருல் மட்டும் விசேஷமா பஷ்யன் அப்படினு தான் இருக்கு दृश्यन् इति न भवति पश्यन् एव भवति मतः इक्त्वाल दृष्ट्वा अन्यत् कुत्रापि भवति दर्शनम् इति क्रियापदத்தை பிரிச்சு சொன்னோம்னா பஷ்யன் इति पश्यनं करोति சொல்ல மாட்டோம் दर्शनं करोति ன்னு தான் சொல்றோம் या दर्शनं करोति इति भवति तावदेव मतः अन्यत्र कुत्रापि एवं नास्ति शत्रुल மட்டும் பைஹார்ட்டா பண்ணிக்கணும் எதுவும் இதெல்லாம் இல்ல ஃபார்முலா சொன்ன கிடையாது இங்க இது வரும் அது नास्ति मत एवं नास्ति तुमुन् प्रत्यये वरुन् भवति दर्शयितुं दर्शयितुं किल सत्यमत दर्शयितुं तुमुल्य दर्शयितुं दा वरम् उत्तमम्
पश्यितुम् इति नास्ति, दर्शयितुं। माता सम्यक् मतः उत्तमं स्मारितवती। இத்தவத்தும் அப்படிதானே குருஜி? திருஷ்டவான் அங்க வரும் இல்லையா, திருஷ்டவான் திருஷ்டவதி, அங்கே திருஷ்டி தான் வரும், இத்வா வரும். சத்தியம் சத்தியம். अस्तु महोदय वदतु माता। भजति भजति அந்த भजन பண்றோம் அந்த भजति सत्यमे भजति तदेव भजितल इति क्रियापदं, भजति इति क्रियापदम्। इतोपि अभ्यासः अधो निर्दिष्टानां क्रियापदानां शत्रन्त पुल्लिंग एकवचनान्तं रूपं बहुवचनान्त रूपं च उदाहरणानुसारं लिखत इति अस्ति। उदाहरणार्थं पाठयति, पाठयन्, पाठयन्तः। प्रश्नं पठन्तु, अनन्तरम् उत्तरं च वदन्तु। अनुसरति, अनुसरन्, अनुसरन्तः। उत्तमम्। आलपति, आलपन्, आलपन्तः। सत्यम्, आलपन्, आलपन्तः। स्खलति, स्खलन्, स्खलन्तः। सम्यक्। गायति, गायन्, गायन्तः। उत्तमम्। गुरुजी, आलपति मीनिंग वदामि वदामि माता, अवश्यं। सर्वं समापयामः, अनन्तरं प्रश्नं करोमि, भवन्तः एव वदन्ति। वदतु। पृच्छति, पृच्छन्, पृच्छन्तः। सम्यक्। वर्णयति, वर्णयन्, वर्णयन्तः। सम्यक्। परिशीलयति, परिशीलयति, परिशीलयन्, परिशीलयन्तः। उत्तमम्। कीलयति, कीलयन्, कीलयन्तः। उत्तमम्। भाययति, भाययन्, भाययन्तः। सम्यक्। प्रविशति, प्रविशन्, प्रविशन्तः। सम्यक्। अधुना अत्र संशय अर्थं न जानीमः इति। आलपति, आलपति कः अर्थः? நம்ம சங்கீதத்துல வரும் இல்லையா, ஆலாபனம் பண்றது அப்படின்னு. ஆலபதி இत्युक्ते பேசுதல், உரையாடுதல், அட்ரஸிங் इति वदामः। समान वदति, भाषते इति क्रियापदस्य यः अर्थः अस्ति सः अर्थः एव भवति। अन्यत् भाययति इत्युक्ते कः अर्थः? பயப்படுத்துதலா குருஜி? பயமுறுத்துதல்। सत्यमाता, பயமுறுத்துதல்। भाययति इति, बिभेति इति वदामः, तस्यैव भाययति, भयं कोडुत्तुदल, பயமுறுத்துதல் इति अर्थः। सम्यक् माता। அப்ப அதுல குருஜி அதுல பாயயன், பாயயந்தக வருமா குருஜி? சத்தியம், பாயயந்தி இல்லையா, பகுவச்சனம் இதி எடுத்துடுங்க, பாயயன், பாயயந்தः। ஓகே, उत्तमम्। वाक्यरूपेण अस्ति उदाहरणानुगुणं वाक्यानि रचयत। शिशुः धावति, पतति, शिशुः धावन् पतति। प्रश्नं पठन्तु, उत्तरं च वदन्तु। अनुजः आगच्छति, वदति, अनुजः आगच्छन् वदति। उत्तमम्। पिता पश्यति, पृच्छति, पिता पश्यन् पृच्छति। उत्तमम्। राघवः जिघ्रति, तुष्यति, राघवः जिघ्रन् तुष्यति। तुष्यति। उत्तमम्। श्रीनिवासः वादयति, नृत्यति, श्रीनिवासः वादयन् नृत्यति। उत्तमम्। रजकः क्षालयति, पश्यति, रजकः क्षालयन् पश्यति। सम्यक्। बालकः इच्छति, स्पृशति, बालकः इच्छन् स्पृशति। उत्तमम्। शिक्षकः पाठयति, पाठयति, लिखति,
शिक्षकः पाठयन् लिखति। समीचीनम्। कृष्णः चोरयति चिन्तयति। कृष्णः चोरयन् चिन्तयति। सत्यं, कृष्णः चोरयन् चिन्तयति। अस्तु, बालकः कृष्णफलकं पश्यति लिखति, वदन्तु। बालकः कृष्णफलकं पश्यन् लिखति। उत्तमं। बालकः पाठं शृणोति, स्मरणे स्थापयति। बालकः शृण्वन् स्मरणं करोति, चिन्तने स्थापयति इति उक्तवान्। सम्यक्, उत्तमं, समीचीनम्। अवगच्छन्ति कथं वाक्यनिर्माणं करणीयमिति। भवन्तः सामान्यक्रियापदं वदन्तु। क्रियापदम् इत्युक्ते वाक्यरूपेण वदन्तु। अहं शत्रुप्रतिं योजयित्वा वदामि, वदन्तु। உங்களுக்கு ஒரு ஐடியா கிடைக்கும் कथं वक्तव्यमिति। वदन्तु। भवन्तः सामान्यवाक्यं वदन्तु, अहं वाक्यं शत्रुरूपं योजयित्वा वदामि। रामः गायति नृत्यति। रामः गायन् नृत्यति। पुल्लिङ्गे वदन्तु। पितामहः पठति स्मरति। पितामहः पठन् स्मरति। कृष्णः पठति वदति। कृष्णः पठन् वदति। शिशुः पिबति कथां शृणोति। शिशुः पिबन् कथां शृणोति। कृष्णः वादयति गायति। कृष्णः वादयन् गायति। उत्तमम्। बालकः खादति दूरदर्शनं पश्यति। बालकः खादन् दूरदर्शनं पश्यति। बालकः खादति पानीयम् अपि पिबति। बालकः खादन् पानीयम् अपि पिबति। उत्तमम्। हरीशः नमति श्लोकं वदति। हरीशः नमन् श्लोकं वदति। उत्तमम्। कृष्णः नवनीतं चोरयति खादति। कृष्णः नवनीतं चोरयन् खादति। उत्तमम्। कर्मकारकः प्रक्षालयति गायति। कर्मकरः प्रक्षालयन् गायति। उत्तमम्। अतः अस्तु, अवगतं। भवन्तः स्वयम् एवं चिन्तयन्तु मित्राणि। प्रथमं बालकः पठति निद्रां करोति, बालकः पठन् निद्रां करोति। सर्वत्र पठन् लिखन् गच्छन् विशेषक्रियापदं किञ्चित् यावत् परिवर्तितं भवति। तेषां पठनम् अवश्यं करणीयमेव, अन्यमार्गः नास्ति। अग्रे पश्यामः। सामान्यतया 99% सरलानि क्रियापदानि एव। पठति, लिखति, गच्छति, पृच्छति, तुष्यति, नृत्यति, स्मरति, लिखति, चिन्तयति। बहूनि क्रियापदानि सामान्यक्रियापदानि भवन्ति। तान् प्रयोगं कुर्वन्तु। प्रायः करोति क्रियापदத்துக்கு தெரிஞ்சா கொஞ்சம் ஓரளவுக்கு தெரிஞ்சுக்கலாம். இல்ல கரோதி எல்லா இடத்துலயும் சேர்த்திப்போம் கரோதி इति। कुर्वन् स्त्रीलिङ्गे नकारमे இருக்காது, कुर्वति इति भवति। नपुंसकलिङ्गे कुर्वत् इति भवति। अस्तु, भवतु। तद् कथमस्ति बहुवचने? कुर्वन्, कुर्वन्तौ, कुर्वन्तः एवमतः। कुर्वन्, कुर्वन्तौ, कुर्वन्तः इति पुल्लिङ्गे। स्त्रीलिङ्गे कुर्वती, कुर्वत्यौ, कुर्वत्यः स्त्रीलिङ्गे। नपुंसकलिङ्गे தெரியும் जगत्, जगति, जगन्ति मरि। कुर्वत्, कुर्वती, कुर्वन्ति इति भवति मातः। ददाति महोदय। ददाति बहु विशेष क्रियापदம்। पुल्लिङ्गத்துல नपुंसकलिङ्ग மாதிரி தான் இருக்கும், ददत् தான்। बालकः पुस्तकं ददत् सन्तुष्यति इति। अत्र पश्यन्तु, किञ्चित् न जानीमः चेत् क्रियारूपम्, अत्र विशेषक्रियापदं तु अग्रे पठामः। तथापि एकवारं दर्शयामि। अष्टाध्यायी नास्ति, अभ्यास.in इति वेब्सैट् अस्ति। संस्कृत अभ्यासया.in इति वेब्सैट् अस्ति। तत्र गत्वा रूपाणि इति सन्ति किल, अत्र रूपेषु कृदन्तरूपाणि एव पठन्तः स्मः। क्रियापदानि नास्ति, तिङन्तक्रियापदानि नास्ति, कृदन्तरूपाणि। अतः कृदन्तरूपाणि इति यत्र सन्ति यदस्ति तद् नोदयन्तु। अत्र अन्वेषणं कुर्वन्तु।
अन्विषामः कथं साक्षात् क्रियारूपं स्थापयितुं शक्नुमः अथवा धातुमपि स्थापयामः। ददाति किं कः धातुः? दा दा धातु धातुः दा धातुः भवति। उत्तमं। तर्हि दा इति स्थापयामः, स्वयम् आगच्छति। अत्र पश्यन्तु, दानम्, अनियर् प्रत्ययः दानीयः, तथैव न्युल् प्रत्ययः, तत्सर्वं न पठितवन्तः। तुमुन् जानीमः दातुं, तव्यत् दातव्यः, दातव्या दातव्यं त्रिषु तृच् प्रत्ययः अस्ति तद् मास्तु। इक्त्वा प्रत्ययः अस्ति, दत्त्वा, इक्तवतु दत्तवान् दत्तवती, इक्तः प्रत्ययः दत्तः दत्ता इति दत्तं। तथैव शत्रुप्रत्ययः यच्छन् यच्छन्ति इति रूपं दत्तमस्ति, परन्तु ददत् इति अपि भवति। ददत् इङ्ग कुडुकल किमर्थम् इति न ज्ञायते। यच्छन् यच्छन्तौ यच्छन्तः इति रूपमेव दत्तमस्ति। ददत् इति अपि भवति पुत्राणि। वदतु माता, वदतु। ददत् अनन्तरं द्विवचनं ददत् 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 ददतौ भवन्तौ इत्येव ददतौ इति भवति। नकारः अपि न भवति, तदेव किञ्चित् मम स्मरणे अपि नास्ति। ददतौ दत्तः दत्तः इति न भवति किल माता, इक्तः प्रत्ययः दत्तः इति। जुहोत्यादिगणे भवति वा? ददानः शानित् प्रत्ययः नास्ति। नास्ति एतदपि। अस्तु, तद् कुत्र अस्ति इति अहम् अत्र न द्रष्टुं शक्नुमः, परन्तु पुस्तके अस्ति, शिक्षापुस्तके एव अस्ति। विशेषक्रियापदं ददातिक तस्य रूपं महोदय, ददाति ददति ददत् ददन्तौ ददन्तः ददत् तदेव ददत् इति पुल्लिङ्गे ददतौ ददतः ददत् ददतौ ददतः इति भवति। सत्यमतः एकं कार्यं कुर्मः, अत्र सर्च् मध्ये ददत् अप्पडिन् इत्येव स्थापयामः। अन्वेषणे यत्र ददत् किल ददत् इति शत्रुरूपं पुल्लिङ्गे दर्शयति मित्राणि। अत्र ददत् ददतौ ददतः, ददत् ददतौ ददतः पुल्लिङ्गे अपि नपुंसकलिङ्गम् इव भवति। पश्यन्तु, अत्र स्त्री नपुंसकलिङ्गे ददत् ददति ददन्ति। अहम् एकवचने एव नपुंसकलिङ्गे एव भवति इति उक्तवान्। द्विवचने बहुवचने परिवर्तनमस्ति, स्मर्यताम्। जगत् शब्दवत् भवति नपुंसकलिङ्गे, अत्र पुल्लिङ्गे एकवचने ददत् इत्येव भवति, तदेव उक्तवान्। ददत् ददतौ ददतः इति रूपं किञ्चित् जानीमः चेत् समीचीनम्। अस्तु, उत्तमम्। समयः गच्छति, अन्यथा विशेषतया किमपि नास्ति। इतोपि अभ्यासः अत्र दत्तः अस्ति, समापयामः। शत्रन्तं पदं प्रयुज्य वाक्ये योजयत इति। युवकाः, किमस्ति अत्र पदं किञ्चित् ब्लर् अस्ति। युवकाः पुस्तके किमस्ति? यानं चालयन्तः सम्भाषणं कुर्वन्ति। युवकाः यानं चालयन्ति सम्भाषणं कुर्वन्ति इति पदं, तदा वाक्यरूपेण शत्रुरूपं योजयित्वा युवकाः यानं चालयन्तः सम्भाषणं कुर्वन्ति इति। अस्तु, तर्हि प्रश्नं पठन्तु, उत्तरं च वदन्तु। व्याघ्रः हरिणं पश्यन्ति। व्याघ्राः हरिणं पश्यन्ति शीघ्रं धावन्ति। व्याघ्रः हरिणं पश्यन्तः, व्याघ्राः हरिणं पश्यन्तः शीघ्रं धावन्ति। पश्यन्तः, उत्तमम्।
अर्चकाः मन्त्रं वदन्ति अर्चनां कुर्वन्ति अर्चकाः मन्त्रं वदन्तः अर्चनां कुर्वन्ति सम्यक् उत्तमम् धीवराः जालं प्रसारयन्ति गीतं गायन्ति धीवराः जालं प्रसारयन्तः गीतं गायन्ति उत्तमं सम्यक् बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति बालकाः आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति उत्तमं तरुणाः धनं सम्पादयन्ति आनन्दम् अनुभवन्ति तरुणाः धनं सम्पादयन्तः आनन्दम् अनुभवन्ति सम्यक् अध्यापकाः पाठं बोधयन्तः प्रश्नान् क्षम्यताम् अध्यापकाः पाठं बोधयन्ति प्रश्नान् पृच्छन्ति अध्यापकाः पाठं बोधयन्तः प्रश्नान् पृच्छन्ति उत्तमं सम्यक् मातः समीचीनं बहूनि वाक्यानि अभ्यासरूपेण ज्ञातवन्तः अग्रे पदसङ्ग्रहः अपि अस्ति तेषां पठनम् अग्रे करिष्यामः अद्य एतावत् पर्यन्तं पर्याप्तं